ओम श्री गणेशाय नमः। अथ श्री हनुमतस्वरमाला स्तोत्र। अंजनागर्भ संभूतं अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। आदित्यसदृशं बालम् अरुणोदयसंभवम् नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। इंगितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ईश्वरस्यांशसम्भूतं ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ओरोवेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऋक्षाखाध्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऋ इत्यादिवर्णानां उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। एक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ओषधाद्रिसमानीतं दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। श्रीसङ्कष्टमोचनस्तोत्रम् सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधिरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः। सोत्साहलङ्घितमहार्णवपौरुषश्रीः लङ्कापुरीप्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचयप्रवीरः प्राभञ्जनिर्जयति मरकटसार्वभौमः। द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायचक्रवर्ती काशीस्तदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः। नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छति सिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः। श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घना घनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु। जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभुरुदुच्चतुभूतगेनः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः
वर्णीश्वरः सविधि शिक्षितकालनेमिः पञ्चाननोपनयतां विपदोधिदेश उद्यतभानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षोगणः समवर्तोद्यतवारिधोद्धतरवः प्रोच्चैर्गदा विभ्रमः श्रीमान्मारुतनन्दनः प्रतिदिनं ध्येयो विपद्भञ्जनः रक्ष्यः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कष्टमोचन विभो स्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनममङ्गलवारणाय दाम्पत्यदीर्घसुख सर्वमनोरथाप्तिं श्रीमारुतेः स्तवशतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समनुचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितं श्री आञ्जनेयस्तोत्रम् रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालं रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसान्तं सकलदिशयशं रामदूतं नमामि खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशं खं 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 कल्पवृक्षं मणिमयमुकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयशं रामदूतं नमामि इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्य साम्राज्यलाभम् इं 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 सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयशं रामदूतं नमामि सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं सं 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 सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयं सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं सं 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 सावधानं सकलदिशयशं रामदूतं नमामि हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमं हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हंस हंसं सकलदिशयशं रामदूतं नमामि अञ्जनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इङ्गितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरस्यांशसम्भूतं ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभो नमामि रामदूतं तं
सर्वकार्यार्थसिद्धये ओरो वेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋक्षाखाध्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये रील् इत्यादि वर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमान शरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ओषधाद्रिसमानीतं दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये श्रीसङ्कष्टमोचनस्तोत्रम् सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधिरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीः लङ्कापुरीप्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचयप्रवीरः प्राभञ्जनिर्जयति मरकटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायचक्रवर्ती काशीस्तदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छति सिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षं रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घना घनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभुरुदुच्चतुभूतगेनः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णेश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोधिदेश उद्यतभानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षोगणः समवर्तोद्यतवारिधोद्धतरवः प्रोच्चैर्गदा विभ्रमः श्रीमान्मारुतनन्दनः प्रतिदिनं ध्येयो विपद्भञ्जनः रक्ष्यः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कष्टमोचनविभो स्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनममङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं
श्रीमारुतेः स्तवशतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समनुचिन्त्य पठेत् सुधीरः तस्मै प्रसाद सुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः संकष्टमोचनस्तोत्रं शंकराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितं श्री आञ्जनेयस्तोत्रम् रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालं रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसान्तं सकलदिशयशं रामदूतं नमामि खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशं खं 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 कल्पवृक्षं मणिमयमुकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयशं रामदूतं नमामि इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्य साम्राज्यलाभम् इं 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 सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयशं रामदूतं नमामि सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं सं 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 सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयं सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं सं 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 सावधानं सकलदिशयशं रामदूतं नमामि हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमं हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हंस हंसं सकलदिशयशं रामदूतं नमामि अञ्जनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इङ्गितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरस्यांशसम्भूतं ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरं उदारचरितं विभो नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ओरोवेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये रिक्षाखाध्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये रील् इत्यादि वर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमान शरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये
एक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ओषधाद्रिसमानीतं दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये श्रीसङ्कष्टमोचनस्तोत्रम् सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधिरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीः लङ्कापुरीप्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचयप्रवीरः प्राभञ्जनिर्जयति मरकटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायचक्रवर्ती काशीस्तदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छति सिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षं रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घना घनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभुरुदुच्चतुभूतगेनः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णेश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोधिदेश उद्यतभानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निस्पिष्टरक्षोगणः समवर्तोद्यतवारिधोद्धतरवः प्रोच्चैर्गदा विभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपद्भञ्जनः रक्ष्यः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कष्टमोचनविभुः स्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनममङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतेः स्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समनुचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणैर्पितं श्री आञ्जनेयस्तोत्रम् रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदष्ट्राकरालं रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसां तं सकलदिशयशं
रामदूतं नमामि। खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशं खं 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 कल्पवृक्षं मणिमयमुकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयशं रामदूतं नमामि। इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्य साम्राज्यलाभम् इं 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 सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयशं रामदूतं नमामि। सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं सं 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 सत्यगीतं सकलमुनिस्फुतं शास्त्रसम्पत्करीयं सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं सं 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 सावधानं सकलदिशयशं रामदूतं नमामि। हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमं हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हंसं सकलदिशयशं रामदूतं नमामि। अञ्जनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इङ्गितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरस्यांशसम्भूतं ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ओरोवेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋक्षाखाध्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये रील् इत्यादि वर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमान शरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ओषधाद्रिसमानीतं दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये श्रीसङ्कष्टमोचनस्तोत्रम् सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधिरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीः
लङ्कापुरी प्रदहन प्रथित प्रभावः घोराहव प्रमथिता ऋचय प्रवीरः प्राभञ्जनिर्जयति मरकट सार्वभौमः द्रोणाचलानयनवर्णित भव्यभूतिः श्रीरामलक्ष्मण सहाय चक्रवर्ती काशीस्तदक्षिणविराजित सौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छति सिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षं रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घना घनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभुरुदुच्चतुभूतगेनः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्र परिरम्भवरप्रसादः वर्णेश्वरः सविधि शिक्षितकालनेमिः पञ्चाननोपनयतां विपदोधिदेश उद्यतभानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निस्पिष्टरक्षोगणः समवर्तोद्यतवारिधोद्धतरवः प्रोच्चैर्गदा विभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपद्भञ्जनः रक्ष्यः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कष्टमोचन विभो स्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनममङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतेः स्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समनुचिन्त्य पठेत् सुधीरः तस्मै प्रसाद सुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितं श्री आञ्जनेयस्तोत्रम् रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदष्ट्राकरालं रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसान्तं सकलदिशयशं रामदूतं नमामि खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशं खं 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 कल्पवृक्षं मणिमयमुकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयशं रामदूतं नमामि इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्य साम्राज्यलाभम् इं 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 सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयशं रामदूतं नमामि सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं सं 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 सत्यगीतं सकलमुनिस्फुतं शास्त्रसम्पत्करीयं
सं सामवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं सं सावधानं सकलदिशयशं रामदूतं नमामि। हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमं हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हंसं सकलदिशयशं रामदूतं नमामि। अञ्जनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। इङ्गितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ईश्वरस्यांशसम्भूतम् ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऊरोवेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऋक्षाखाध्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऋ इत्यादि वर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। एधमान शरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। एक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ओषधाद्रिसमानीतं दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। श्रीसङ्कष्टमोचनस्तोत्रम् सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधिरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः। सोत्साहलङ्घितमहार्णवपौरुषश्रीः लङ्कापुरीप्रदहनप्रथितप्रभावः घोराहवप्रमथिता ऋचयप्रवीरः प्राभञ्जनिर्जयति मरकटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायचक्रवर्ती काशीस्तदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छति सिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घना घनघटा विकटाट्टहासः
श्रीकृष्णपक्षभरणः शरणं ममास्तु। जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभुरुदुच्चतुभूतगेनः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोधिदेश। उद्यतभानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निस्पिष्टरक्षोगणः समवर्तोद्यतवारिधोद्धतरवः प्रोच्चैर्गदा विभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपद्भञ्जनः रक्ष्यः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कष्टमोचन विभो स्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनममङ्गलवारणाय दाम्पत्यदीर्घसुख सर्वमनोरथाप्तिं श्रीमारुतेः स्तवशतावृत्तिरातनोति। स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समनुचिन्त्य पठेत् सुधीरः तस्मै प्रसाद सुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः। सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितं। श्री आञ्जनेयस्तोत्रम्। रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदष्ट्राकरालं रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसान्तं सकलदिशयशं रामदूतं नमामि। खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशं खं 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 कल्पवृक्षं मणिमयमुकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयशं रामदूतं नमामि। इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्य साम्राज्यलाभम् इं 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 सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयशं रामदूतं नमामि। सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्ष्यं सुरक्षं सं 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 सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयं सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं सं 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 सावधानं सकलदिशयशं रामदूतं नमामि। हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमं हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हंस हंसं सकलदिशयशं रामदूतं नमामि। अञ्जनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। इङ्गितज्ञस्य रामस्य
दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरस्यांशसम्भूतम् ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभो नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ओरो वेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋक्षाखाध्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये रीलृ इत्यादि वर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमान शरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ओषधाद्रिसमानीतं दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभो नमामि रामदूतं तं सर्वकार्यार्थसिद्धये श्रीसङ्कष्टमोचनस्तोत्रम् सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधिरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीः लङ्कापुरीप्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचयप्रवीरः प्राभञ्जनिरजयति मरकटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायचक्रवर्ती काशीस्तदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छति सिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घना घनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभुरुदुच्चतुभूतगेनः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णेश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोधिदेश उद्यतभानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षोगणः समवर्तोद्यतवारिधोद्धतरवः प्रोच्चैर्गदा विभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपद्भञ्जनः रक्ष्यः पिशाचभयनाशनमामयाधि
प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं संकष्टमोचन विभोस्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनममङ्गलवारणाय दाम्पत्यदीर्घसुख सर्वमनोरथाप्तिं श्रीमारुतेः स्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समनुचिन्त्य पठेत् सुधीरः तस्मै प्रसाद सुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः संकष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितं श्री आञ्जनेयस्तोत्रम् रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालं रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसान्तं सकलदिशयशं रामदूतं नमामि खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशं खं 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 कल्पवृक्षं मणिमयमुकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयशं रामदूतं नमामि इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्य साम्राज्यलाभम् इं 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 सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयशं रामदूतं नमामि सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं सं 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 सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयं सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं सं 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 सावधानं सकलदिशयशं रामदूतं नमामि हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमं हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हंस हंसं सकलदिशयशं रामदूतं नमामि